देवहूतिरुवाच अधाप्यजोन्तस्सलिलेशयानं भूतेन्द्रियार्थात्ममयं वपुस्ते गुणप्रवाहं सदशेषबीजं दिध्यौ स्वयं यज्जडराब्जजातः स एव विश्वस्य भवान् विधत्ते गुणप्रवाहेण विभक्तवीर्यः सर्गाद्यनिहो विदधाभिसन्धिरात्मेश्वरो तर्क्य सहस्रशक्तिः सत्वं भृतो मे जठरेण नाथः कथं नु यस्योदर एतदासीत् विश्वं युगान् देवडपत्रयेकः शीते स्म मायाशिशुरं घृपानः त्वं देहतन्त्रः प्रशमाय पाप्मनां निदेशभाजां च विभो विभूतये यथावतारास्तवसूकरादयस्तधायमप्यात्मबोपलब्धये यन्नामधेयश्रवणानुकीर्तनाद्यल् प्रह्वणाद्यल् स्मरणादभिक्वचित् श्वादोऽपि सद्यः सवनाय कल्पते कुतः पुनस्ते भगवन्नु दर्शनात् अहो बदश्वपचोतो गरीयान् यज्जिह्वाग्रे वर्तते नाम तुभ्यं ते भुस्तपस्ते जुहुवुस्सुरार्या ब्रह्मानु नू चुन्नामगृणन्दिये तं त्वामहं ब्रह्मपरं पुमांसं प्रत्यगस्रोतस्यात्मनि संविभाव्यं स्वतेजसाध्वस्तगुणप्रवाहं वन्दे विष्णुं कपिलं वेदगर्भं वन्दे विष्णुं कपिलं वेदगर्भं वन्दे विष्णुं कपिलं वेदगर्भं सर्वत्र गोविन्द நாம சங்கீர்த்தனம் ஊவிந்த